स्वाहा। पुरुष एवेदगं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येशानः यधन्नेनातिरोहति एतावानस्य महिमा स्वाहा। लक्ष्मीनारायणाय स्वाहा। लक्ष्मीनारायणाय इदं नमः। कांसोऽस्मितां हिरण्यप्राकारमार्द्रां जलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां त्रामिहोपक्वये श्रियं स्वाहा। लक्ष्मीनारायणाय स्वाहा। लक्ष्मीनारायणाय इदं नमः। यधन्नेनातिरोहति एतावानस्य महिमा अतो जायाङ्गश्च पूरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध उदयत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं जक्रामतु शासनानसने अभि स्वाहा। लक्ष्मीनारायणाय स्वाहा। लक्ष्मीनारायणाय इदं नमः। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्ठामुदारां तां पद्मिनीमीं शरणमहं प्रबद्धे अलक्ष्मीर्मेनस्य तां त्वां वृणे स्वाहा। लक्ष्मीनारायणाय स्वाहा। लक्ष्मीनारायणाय इदं नमः। लक्ष्मीनारायणाय स्वाहा। लक्ष्मीनारायणाय इदं नमः। स्वाहा। पुरुष एवेदगं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येशानः यधन्नेनातिरोहति एतावानस्य महिमा स्वाहा। लक्ष्मीनारायणाय स्वाहा। लक्ष्मीनारायणाय इदं नमः। कांसोऽस्मितां हिरण्यप्राकारमार्द्रां जलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां त्रामिहोपक्वये श्रियं स्वाहा। लक्ष्मीनारायणाय स्वाहा। लक्ष्मीनारायणाय इदं नमः। यधन्नेनातिरोहति एतावानस्य महिमा अतो जायाङ्गश्च पूरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध उदयत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं जक्रामतु शासनानसने अभि स्वाहा। लक्ष्मीनारायणाय स्वाहा। लक्ष्मीनारायणाय इदं नमः। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्ठामुदारां तां पद्मिनीमीं शरणमहं प्रबद्धे अलक्ष्मीर्मेनस्य तां त्वां वृणे स्वाहा। लक्ष्मीनारायणाय स्वाहा। लक्ष्मीनारायणाय इदं नमः। लक्ष्मीनारायणाय स्वाहा। लक्ष्मीनारायणाय इदं नमः।